श्री शारदेश कवच श्री गणेशाय नमः। देवी उवाच कवचं शारदेशस्य कृपया ब्रूहि शंकर। शिव उवाच कवचस्यास्य गणको दृढिसमुद्भवः ग्रं बीजं प्रणव शक्ति स्वाहा वै कीलकं स्मृतं न्यसा सद्यानन्दय सर्वे मंत्रवत् परिकीर्तिताः। रमेशः पूर्वतः पातु वह्निकोणे रमावतु दक्षिणे पातु मां शंभुः नैऋत्यां गिरिनन्दिनी पश्चिमे पातु मां माये वायव्यां रतिसुन्दरी उत्तरे पातु मां ब्रह्मा रौद्रायां तु सरस्वती आकाशे पुष्टिविघ्नेशः पातु मां पुष्टिसंयुतः पाताले मूषकः पातु चतुर्ब्रह्मस्वरूपवान् एवं दशदिशो रक्षेत् पञ्चैकाकृतिधारकः शिखायां गुणपः पातु गुणाधारस्वरूपवान् मूर्धानं पातु मे श्वेतः सुधामूर्तिर्निरन्तरं विघ्नेश्वरः बालदेशं भूमध्यं ज्ञानदायकः श्रवणो मणिकर्णीशो महानन्दः कपोलयोः दन्तान्मे स्थूलदन्तोव्याजिह्नां वागीश्वरीपतिः ओष्ठौ मे पातु पीयूषदायको विष्णुपूजितः चिबुकं प्रतिवादिमुखस्तम्भकरोवतु कण्ठं विषनाशको व्यात् वक्षो मे शूर्पकर्णकः पञ्चप्राणान् सदा पातु मृतसञ्जीविनीपतिः दौर्भाग्यनाशकस्कन्धौ बाहु मे यक्षिणीपतिः ऊरु उदारगणपो लिंगं मे सृष्टिलिङ्गकः अंडं बीजगणेशो व्याद्गुदं विघ्नविनाशकः पृष्ठं मेरुधनुष्पाणिः जानुनी मे जयप्रदः जङ्घायुग्मं ह्रस्व जङ्गोपादु मृत्युविनाशकः सर्वाङ्गानि शारदेशः पातु मां विघ्ननाशकः दिवाव्यानवनीतेशे रात्रावाज्ञानगणेश्वरः अटव्यां पर्वताग्रे वा गमनादिषु दशबाहुधरः पातु भार्यान्मे शारदेश्वरः पुत्रान् पुत्रीर्गुरून् भृत्यान् पातु मां मुद्गरायुधः धियं विद्यां धनं गेहं पातु पीयूष विग्रहः सर्वदा मां सदा पातु ज्ञानमण्डप संस्थितः भूर्जपत्रे लिखिद्वेदं यः कंठे धारये नरः न भयं जायते तस्य ग्रहरोगपिशाचतः य इदं कवचं पुण्यं महारोगनिवारकम् अपमृत्युहरं सौख्यदायकं भक्तिपूर्वकं प्रातःकाले च मध्याह्ने सायंकाले तवा उषःकाले च संग्रामकाले शयनकालके प्रवासे च पठेद्भक्त्या ध्यात्वा च शारदापतिं सर्वत्र सुखमाप्नोति गुणेशेन सुरक्षितः मृत्युरोगहरं चैतत् पठनीयं विशेषतः राजानो वक्ष्यतां यान्ति रिपुनो यान्ति दास्यतां मन्त्रसिद्ध्यन्ति गणेशाः पठनादस्य वर्मणः इदं कवचमज्ञात्वा यो भजेत् शारदापतिं न च सिद्धिम् आप्नोति मूढो वर्षसहस्रकैः शारदागणनाथस्य भक्तेन भावपूर्वकं नित्यं जप्यमिदं श्रेष्ठं कवचं सर्वसिद्धिदं नित्यं जपपरो भक्तो धर्मार्थकाममोक्षकान् विद्यां मेधां श्रियं बुद्धिं यशः कीर्तिमवाप्य च इह भुक्ताखिलान् भोगानां ते स्वानन्दमाप्नुयात् इति श्री विनायक तन्त्रे शारदेश कवचं सम्पूर्णम्।